पञ्चतन्त्रकथाः निरूपकः डॉक्टर विश्वासः संस्कृतभारती बेङ्गलूरु। प्रथमा कथा काकस्य उपायः। कश्चन महावृक्षः आसीत्। तत्र कश्चन काकः पत्न्या सह वसति स्म। तस्य एव वृक्षस्य कोटरे कश्चन कृष्णसर्पः अपि वसति स्म। यदा काकी प्रसूता भवति तदा कृष्णसर्पः तस्याः शावकान् खादति स्म। एतेन काकः काकी च महत् दुःखम् अनुभवतः स्म। अतः एकदा काकः स्वमित्रस्य शृगालस्य समीपं गत्वा उक्तवान्, भोः मित्र, सः कृष्णसर्पः कथञ्चित् मारणीयः, भवान् किमपि उपायं सूचयतु इति। शृगालः एकमुपायं सूचितवान्। तत् श्रुत्वा काकः बहु सन्तुष्टः। तदनन्तरं काकः उड्डयनं कुर्वन् नगरम् आगतवान्। तत्र महाराजस्य प्रासादस्य सरोवरे अतः पुरस्त्रियः जलक्रीडायां मग्नाः आसन्। तासां वस्त्राणि आभरणानि च सरोवरस्य सोपानेषु स्थापितानि आसन्। काकः तत्र गतवान्। एकं सुवर्णहारं स्वीकृत्य अरण्याभिमुखं प्रस्थितवान्। तद्दृष्ट्वा राजभटाः काकम् अनुसृतवन्तः। काकः अरण्यम् आगत्य महावृक्षस्य कोटरे तं हारं पातितवान्। स्वयं दूरं गतवान् च। राजभटाः तत्र आगतवन्तः। कोटरे ते हारं दृष्टवन्तः। तदा तत्र स्थितः कृष्णसर्पः कोपेन बहिः आगतवान्। राजभटाः दण्डप्रहारेण तं मारितवन्तः। हारं च नीतवन्तः। तदनन्तरं काकः पत्न्या सह सुखेन जीवितवान्। कथा समाप्ता। द्वितीया कथा वञ्चकः बकः। कुत्रचित् अरण्यप्रदेशे एकः सरोवरः आसीत्। तत्र बहवः जलचराः आसन्। कश्चन बकः अपि तत्र बहुकालतः वसति स्म। कालान्तरे सः बकः वृद्धः अभवत्। वार्धक्यकारणतः सः मत्स्यान् ग्रहीतुम् अपि असमर्थः अभवत्। इदानीं कथम् आहारः सम्पादनीयः इति चिन्तयन् सः एकम् उपायम् अन्विष्टवान्। सरोवरस्य तीरे स्थित्वा अश्रूणि मुञ्चन् सः रोदनम् आरब्धवान्। तदा कश्चन कर्कटः तस्य समीपम् आगत्य पृष्टवान्, माम, किमर्थं भवान् रोदनं करोति इति। तदा बकः उक्तवान्, अद्य दैवज्ञमुखतः अहम् एकं दुर्वार्तां श्रुतवान्। इतः परं 12 वर्षपर्यन्तम् अत्र अनावृष्टिः भविष्यति इति। अस्माकं सरोवरे किञ्चिदेव जलम् अस्ति। शीघ्रमेव तदापि शुष्कं भविष्यति। तदा मम बान्धवाः भवन्तः सर्वे अपि मृताः भविष्यन्ति किल इति मम अतीव दुःखम् इति। तच्छ्रुत्वा कर्कटः तां वार्ताम् अन्यजलचरान् निवेदितवान्। ते सर्वे अपि भीताः सन्तः बकस्य समीपम् आगतवन्तः। विनयेन तं पृष्टवन्तः, माम, अस्माकं प्राणरक्षणार्थं कोऽपि उपायः अस्ति किम् इति। तदा बकः उक्तवान्, इतः किञ्चित् दूरे अन्यः कश्चन सरोवरः अस्ति। तत्र प्रभूतं जलम् अस्ति। तत् कदापि शुष्कं न भविष्यति। यदि भवन्तः मम पृष्ठम् आरोहन्ति तर्हि अहं भवन्तः सर्वान् तत्र नयामि इति। तदा ते जलचराः महता उत्साहेन तं परितः स्थितवन्तः। बकः तान् पृष्ठे आरोप्य ततः प्रस्थितवान्। किञ्चित् दूरे एका शीला आसीत्। तत्र तान् स्थापयित्वा सः सन्तोषेण खादितवान्। एवमेव सः बहून् जलचरान् खादितवान्। एकस्मिन् दिने कर्कटः उक्तवान्, माम, अद्य मां नयतु इति। अस्तु, अद्य कर्कटस्य मांसं खादामि इति चिन्तयित्वा बकः तं पृष्ठे आरोपितवान्। वध्यशीलां प्रति गतवान् च। कर्कटस्य दूरादेव शीलायां पतितानि अस्थीनि दृष्ट्वा बकस्य दुरालोचनां ज्ञातवान्। अतः सः स्वदन्तद्वयेन
बकस्य कण्ठं दृढं गृहीतवान्। वेदनया रोदनं कुर्वन् सः वञ्चकः बकः मृतः। कथा समाप्ता। तृतीया कथा। नष्टः पिष्टघटः। कस्मिंश्चित् नगरे कश्चन दरिद्रः ब्राह्मणः वसति स्म। सः भिक्षाटनेन जीवनं करोति स्म। कदाचित् सः पिष्टेन पूर्वम् एकं घटं प्राप्तवान्। तं घटं नागदन्ते अवलम्ब्य तस्य अधः उपविश्य सः एकदृष्ट्या घटमेव पश्यति स्म। एकदा रात्रौ सः चिन्तितवान्, यदि देशे दुर्भिक्षः भवेत् तर्हि एतस्य 100 रूप्यकाणां मूल्यं भवेत्। तदा अहम् एतत् विक्रीय तेन धनेन अजद्वयं क्रेष्यामि। कालान्तरे तेन अजसमूहः एव भविष्यति। अनन्तरम् अजसमूहं विक्रीय धेनूः क्रेष्यामि। अनन्तरं ताः विक्रीय महिषीः, ताः विक्रीय अश्वान् च क्रेष्यामि। तानपि विक्रीय यथेष्टं धनं सम्पादयिष्यामि। बृहत् गृहं निर्मापयिष्यामि। तदा कश्चित् ब्राह्मणः आगत्य रूपवतीं स्वकन्यां मह्यं दास्यति। अनन्तरं मम पुत्रः जनिष्यते। देवशर्मा इति तस्य नामकरणं करिष्यामि। यदा सः जानुभ्यां चलितुं समर्थः भविष्यति तदा अहम् अश्वशालायां पुस्तकं पठिष्यामि। तदा देवशर्मा जानुभ्यां चलन् मम समीपम् आगन्तुम् उद्युक्तः भविष्यति। तदा तं बालं ग्रहीतुं तस्य मातरम् आज्ञापयिष्यामि। यदा सा मम वचनं न श्रोष्यति तदा अहं कोपेन पादप्रहारेण तां दण्डयिष्यामि इति। एवं चिन्तयन् सः पादप्रहारं कृतवान् एव। पिष्टेन पूर्णः घटः पतितः, भङ्गः च। अनागतवन्तीं चिन्ताम् असम्भाव्यां करोति यः स एव पाण्डुरः शेते देवशर्मपिता यथा। कथा समाप्ता। पञ्चतन्त्रकथाः। चतुर्थी कथा। उपायेन शक्यं सर्वम्। कस्मिंश्चित् अरण्ये भासुरकः नाम सिंहः वसति स्म। सः अतीव शक्तिशाली। भासुरकः प्रतिदिनम् अनेकान् मृगान् विना कारणं मारयति स्म। एतेन वनस्य अन्ये मृगाः कष्टम् अनुभवन्ति स्म। अतः एकदा ते मृगाः सम्भूय गत्वा भासुरकं प्रार्थितवन्तः, स्वामिन्, विना कारणम् एवं मृगाणां मारणेन भवतः कः लाभः? एकस्य एव मृगस्य खादनेन भवतः उदरं पूर्णं भवति किल? अतः अद्य आरभ्य भवतः आहारार्थं प्रतिदिनम् एकं मृगं वयमेव प्रेषयिष्यामः। भवान् तं मृगं खादतु, अन्यान् मृगान् न पीडयतु इति। तदा भासुरकः उक्तवान्, तथैव अस्तु, परन्तु यस्मिन् दिने मम समीपं मृगः न आगमिष्यति तस्मिन् दिने सर्वान् अपि मृगान् मारयिष्यामि एव इति। मृगाः तत् अङ्गीकृतवन्तः। ततः आरभ्य प्रतिदिनं जातिक्रमेण एकः मृगः भासुरकस्य आहारत्वेन गच्छति स्म। भासुरकः तं खादति स्म। अन्ये मृगाः निर्भयम् अरण्ये सञ्चरन्ति स्म। कदाचित् जातिक्रमेण केनचित् शशकेन भासुरकस्य आहाररूपेण गन्तव्यम् आपतितम्। सः शशकः दुःखेन सिंहसमीपं प्रस्थितवान्। मार्गे एकः कूपः आसीत्। कूपस्य उपरि गमनसमये शशकः स्वस्य प्रतिबिम्बं तत्र दृष्टवान्। तदा तस्य मनसि कश्चन उपायः स्फुरितः। अहं भासुरकम् एतस्मिन् कूपे पातयिष्यामि इति चिन्तयन् सः विलम्बेन भासुरकस्य समीपं गतवान्। अद्य मृगः समये न आगतः इति भासुरकः अतीव कुपितः आसीत्। तदा शशकः मन्दं मन्दं गत्वा प्रणम्य तस्य पुरतः स्थितवान्। तं तर्जयन् भासुरकः उक्तवान्, रे शशकाधम, समये आगन्तव्यम् इति परिज्ञानं नास्ति वा भवतः? भवान् विलम्बं कृतवान् किल? अतः प्रथमं भवन्तं खादित्वा अनन्तरं सर्वं मृगकुलमेव नाशयिष्यामि इति। तदा शशकः विनयेन उक्तवान्, स्वामिन्,
मया अपराधः न कृतः, भवतः समीपं समये आगन्तव्यम् इत्येव अहं प्रस्थितः, परन्तु मार्गे अन्यः एकः सिंहः आसीत्। सः मां दृष्ट्वा पृष्टवान्, भवान् कुत्र गच्छति इति। भासुरकस्य आहारार्थं गच्छामि इति अहम् उक्तवान्। तदा सः उक्तवान्, एतत् मम अरण्यम्, अत्र सर्वे अपि मृगाः मम आज्ञां पालयेयुः। भासुरकः कुत्र अस्ति? सः चोरसिंहः स्यात्। भवान् तम् अत्र आनयतु, आवयोः मध्ये युद्धं भवतु, युद्धे यः जयति सः एव भवन्तं खादतु इति। तस्य सूचनानुसारम् अहम् अत्र आगतवान्, अतः एव विलम्बः जातः इति। एयम्, तर्हि तं सिंहम् इदानीमेव मारयामि, सः कुत्र अस्ति प्रदर्शयतु इति भासुरकः उक्तवान्। शशकः तं कूपसमीपं नीतवान्, कूपं प्रदर्शितवान् च। भासुरकः तत्र जले स्वस्य प्रतिबिम्बं दृष्टवान्, क्रोधेन गर्जनं कृतवान्। कूपतः इतोपि उच्चैः प्रतिध्वनिः आगतः। भासुरकः तं प्रतिबिम्बमेव स्वस्य प्रतिस्पर्धिनं मत्वा तं मारयितुं तस्य उपरि आक्रमणं कृतवान्। कूपमध्ये पतितः सः जले निमग्नः मृतः च। कथा समाप्ता। पञ्चमी कथा, नष्टा मन्दविसर्पिणी। कश्चन महाराजः आसीत्, तस्य शय्यायां मन्दविसर्पिणी नाम यूका वसति स्म। सा यूका महाराजस्य रक्तम् आस्वादयन्ती सुखेन जीवति स्म। एकदा अग्निमुखः नाम कश्चित् मत्कुणः तां शय्याम् आगतवान्। तं दृष्ट्वा मन्दविसर्पिणी उक्तवती, भोः मत्कुण, भवान् किमर्थम् अत्र आगतवान्? भवता अत्र न स्थातव्यम्, शीघ्रमेव इतः गच्छतु इति। तदा अग्निमुखः उक्तवान्, आर्ये, अहं बहुजनानां रक्तम् आस्वादितवान्, परन्तु कुत्रापि मधुरं रक्तं न लब्धम्। भवती अनुमतिं ददाति चेत् एतस्य महाराजस्य मधुरं रक्तं पीत्वा मम जीवनं सार्थकं करोमि इति। मन्दविसर्पिणी उक्तवती, भोः अग्निमुख, अहम् अनुमतिं ददामि, परन्तु महाराजः यदा निद्रावशः भवति तदा अहं प्रथमं तस्य रक्तं पिबामि, तदनन्तरम् एव भवता रक्तं पातव्यम्, त्वरा न करणीया इति। अस्तु, अहं तथैव करोमि इति अग्निमुखः अङ्गीकृतवान्। किञ्चित् कालानन्तरं महाराजः तत्र आगतवान्, शय्यायां सुप्तवान् च। महाराजस्य इतोपि निद्रा न आगता आसीत्। तदानीमेव जिह्वाचापलं निरोद्धम् असमर्थः अग्निमुखः तं दृष्टवान्। महाराजः झटिति शय्यातः उत्थितवान्, सेवकान् आज्ञापितवान्, भोः सेवकाः, शय्यायां किमस्ति इति भवन्तः शीघ्रमेव पश्यन्तु इति। सर्वे अपि सेवकाः सर्वाणि शय्यावस्त्राणि परिशीलितवन्तः। अत्रान्तरे मत्कुणः मञ्चस्य रन्ध्रं प्रविष्टवान्। सेवकाः वस्त्रमध्ये स्थितां मन्दविसर्पिणीं दृष्टवन्तः, मारितवन्तः च। एवं दुष्टाय मत्कुणाय आश्रमस्य दानेन मन्दविसर्पिणी स्वयं नष्टा। अतः प्राज्ञैः उच्यते, दुष्टेभ्यः आश्रयः न दातव्यः इति। कथा समाप्ता। षष्टमी कथा, नीलाभाण्डे पतितः शृगालः। कस्मिंश्चित् वने चण्डरवः नाम शृगालः वसति स्म। एकदा सः आहारम् अन्विष्य नगरम् आगतवान्। तं दृष्ट्वा अनेके शुनकाः भषन्तः समीपम् आगतवन्तः। चण्डरवः भीत्या धावितुम् उद्युक्तः। शुनकाः अपि तस्य अनुसरणं कृतवन्तः। चण्डरवः प्राणभयात् धावन् मार्गे दृष्टं रजकगृहं प्रविष्टवान्। तत्र नीलरसेन परिपूर्णम् एकं महाभाण्डम् आसीत्। चण्डरवः तस्मिन् भाण्डे पतितवान्। यदा सः भाण्डतः बहिः आगतः
तदा तस्य शरीरं समग्रं नीलवर्णमयम् आसीत्। एष एव सः शृगालः इति अजानन्तः शुनकाः अन्यत्र कुत्रापि गतवन्तः। चण्डरवः इतस्ततः अटन् कथञ्चित् वनम् आगतवान्। तत्र अन्ये मृगाः एतं नीलवर्णयुतं शृगालं दृष्ट्वा भीताः पलायनं कुर्वन्ति स्म। तदा चण्डरवः तान् उक्तवान्, भोः प्राणिनः, भीतिः मास्तु। भवतां सर्वेषां रक्षणार्थम् एव चतुर्मुखः ब्रह्मा मां प्रेषितवान् अस्ति। अतः इतः परम् अहमेव भवतां राजा। मम आज्ञा भवद्भिः पालनीया इति। सिंहः, गजः, व्याघ्रः इत्यादयः सर्वे अपि मृगाः तत् अङ्गीकृतवन्तः। एवं चण्डरवः तस्य वनस्य राजा अभवत्। प्रतिदिनं सिंहादयः मृगान् मारयित्वा मांसम् आनीय चण्डरवस्य पुरतः स्थापयन्ति। चण्डरवः आनन्देन तत् खादति। एवमेव सः विनायासं सुखेन जीवति स्म। एकदा चण्डरवः सभायाम् उपविष्टवान् आसीत्। अन्ये प्राणिनः अपि पार्श्वे आसन्। तदा अकस्मात् दूरप्रदेशतः शृगालसमूहस्य कोलाहलः श्रुतः। स्वबान्धवानां ध्वनेः श्रवणात् चण्डरवस्य महान् आनन्दः जातः। तस्य शरीरं पुलकितम् अभवत्। सः उत्थाय आनन्दातिरेकेण नेत्रे निमील्य तारस्वरेण विरौतुम् आरब्धवान्। तदा सिंहादयः प्राणिनः एषः सामान्यः शृगालः एव, न तु ब्रह्मणा प्रेषितः इति ज्ञातवन्तः। अतः एकेन एव प्रहारेण ते तं मारितवन्तः। कथा समाप्ता। पञ्चतन्त्रकथाः। सप्तमी कथा। त्रयः धूर्ताः। कस्मिंश्चित् ग्रामे मित्रशर्मा नाम ब्राह्मणः आसीत्। सः अतीव निर्धनः। कदाचित् सः ग्रामान्तरं गतवान्। तत्रत्यः भूस्वामी अतीव दयालुः आसीत्। सः ब्राह्मणाय दानरूपेण एकम् उत्तमम् अजं दत्तवान्। ब्राह्मणः तम् अजं स्वग्रामम् आनेतुम् उद्युक्तः, परन्तु अजः मार्गे इतस्ततः धावितुम् आरब्धवान्। अतः ब्राह्मणः तम् अजं स्कन्धे निधाय ग्रामाभिमुखं प्रस्थितः। तेन एव मार्गेण त्रयः धूर्ताः आगच्छन्ति स्म। ते ब्राह्मणम् अजं च दृष्ट्वा परस्परं चिन्तितवन्तः, कथञ्चित् एतं ब्राह्मणं वञ्चयित्वा अजम् अपहराम इति। अनन्तरं तेषु एकः वेषपरिवर्तनं कृत्वा ब्राह्मणस्य पुरतः आगत्य उक्तवान्, भोः ब्राह्मणोत्तम, किमेतत् अकार्यं करोति भवान्? शुनकं वहति किल? एतादृशं लोकविरुद्धं कार्यं न करणीयं। जनाः यदि पश्यन्ति तर्हि हसन्ति इति। ब्राह्मणः कोपेन उक्तवान्, किं भवान् अन्धः? अजं शुनकः इति वदति किल भवान् इति। कोपं मा करोतु श्रीमन्, भवान् यथा इच्छति तथैव करोतु। भवतः स्कन्धे स्थितः तु शुनकः एव, न तु अजः इति उक्त्वा सः धूर्तः गतवान्। किञ्चित् कालानन्तरं द्वितीयः धूर्तः आगतवान्। सः ब्राह्मणं दृष्ट्वा आश्चर्यम् अभिनयन् पृष्टवान्, किं भोः ब्राह्मणोत्तम, मृतं वत्सं स्कन्धे वहति किल? एतत् शास्त्रविरुद्धं न वा? किमर्थं भवान् एवं करोति इति। इदानीं ब्राह्मणस्य मनसि संशयः उत्पन्नः। तथापि सः उक्तवान्, किं भोः, भवानपि अन्धः वा? अजं मृतवत्सः इति वदति किल इति। धूर्तः, क्षम्यताम्, अहं वस्तुस्थिति उक्तवान्। भवान् यथा इच्छति तथा करोतु इति उक्त्वा ततः गतवान्। पुनः तृतीयः धूर्तः आगतवान्। सः पृष्टवान्, भोः ब्राह्मण, किमेतत् अकार्यं करोति भवान्? गर्दभं स्कन्धे वहति किल? भवतः बुद्धिः नास्ति किम् इति। तदा ब्राह्मणः चिन्तितवान्, मम स्कन्धे अन्यः प्राणी एव अस्ति इति भाति। एकः शुनकः इति वदति, अन्यः मृतवत्सः इति वदति, एषः गर्दभः इति वदति।
अथवा एषः प्राणी मायावी स्यात्, अतः विभिन्नरूपेण दृश्यते, अतः एषः मया न नेतव्यः इति। एवं चिन्तयित्वा सः अजं परित्यज्य धावितवान्। ते त्रयः अपि धूर्ताः अजं गृहीत्वा मारयित्वा यथेष्टं खादितवन्तः। कथा समाप्ता। अष्टमी कथा कर्कटस्य उपायः। कस्मिंश्चित् वने कश्चन वटवृक्षः आसीत्। तस्मिन् वृक्षे बहवः बकाः वासं कुर्वन्ति स्म। वृक्षस्य कोटरे एकः कृष्णसर्पः अपि वासं करोति स्म। एकदा कृष्णसर्पः एकस्य बकस्य शावकान् खादितवान्। तदा सः बकः अत्यन्तं दुःखितः अभवत्। सः एकस्य सरोवरस्य तीरम् आगत्य नेत्राभ्याम् अश्रूणि मुञ्चन् स्थितवान्। तदा एकः कर्कटः तं पृष्टवान्, माम, किमर्थं भवान् रोदनं करोति इति। तदा बकः उक्तवान्, कृष्णसर्पः मम शावकान् खादितवान्, अतः अहं दुःखितः अस्मि। तस्य दुष्टसर्पस्य मारणार्थं भवान् एकम् उपायं वदतु इति। तदा कर्कटः चिन्तितवान्, वस्तुतः एषः बकः अस्माकं जातिवैरी, अतः अहं कृष्णसर्पं मारयितुं तादृशम् उपायं वदामि येन बकस्य अपि मरणं भवेत् इति। अनन्तरं सः उक्तवान्, माम, भवान् एतस्य नकुलस्य बिलद्वारतः कृष्णसर्पस्य कोटरपर्यन्तम् अपि मत्स्यखण्डान् क्षिपतु। नकुलः तेन एव मार्गेण आगत्य कृष्णसर्पं मारयिष्यति इति। बकः तथैव कृतवान्। नकुलः मत्स्यखण्डान् खादन् अग्रे अग्रे आगत्य कृष्णसर्पस्य कोटरं दृष्टवान्। कृष्णसर्पं मारितवान्। अनन्तरं शनैः शनैः तस्मिन् वृक्षे स्थितान् सर्वान् बकान् अपि मारितवान्। कथा समाप्ता। नवमी कथा व्यर्थः मूर्खोपदेशः। कश्चन तमालवृक्षम् आसीत्। तस्य वृक्षस्य शाखायाम् एकः नीडः आसीत्। तत्र कश्चन चटकः पत्न्या सह वसति स्म। कदाचित् वर्षाकालः आगतः। बहिः सर्वत्र शीतलं वातावरणम् आसीत्। नीडे तु औष्ण्यमासीत्। ततः चटकः निरातङ्कः आसीत्। तदा कश्चन वानरः तत्र आगतवान्। वृष्ट्या तस्य शरीरं क्लिन्नम् आसीत्। शैत्येन सः कम्पते स्म। सः वानरः दन्तवीणां वादयन् वृक्षम् आरुह्य उपविष्टवान्। तं दृष्ट्वा चटका उक्तवती, किं भोः, भवतः हस्तपादसहितं सुदृढं शरीरम् अस्ति, तथापि एकं गृहं निर्माय तत्र वासं कर्तुं भवान् किं न शक्नोति? किमर्थम् एवं शीतपीडाम् अनुभवति भवान् इति। तत् श्रुत्वा वानरः उक्तवान्, रे अधमे, किमर्थं मौनेन न तिष्ठति भवती? मम विषये भवती किमर्थं चिन्तयति इति। परन्तु चटका मौनेन न स्थितवती। पुनः तथैव उपदेशम् आरब्धवती। तदा वानरस्य महान् कोपः आगतः। सः तां शाखाम् आरुह्य चटकायाः नीडं शतधा खण्डशः कृतवान्। एवं मूर्खम् उद्दिश्य उपदेशेन चटकायाः नीडः एवं नष्टः अभवत्। कथा समाप्ता। पञ्चतन्त्रकथाः। दशमी कथा बलवान् कः। पुरातनकाले गङ्गातीरे कश्चन आश्रमः आसीत्। तत्र याज्ञवल्क्यः नाम महर्षिः वसति स्म। सः कदाचित् श्येनमुखात् पतिताम् एकां मूषिकां दृष्टवान्। करुणया सः तां मूषिकाम् आश्रमं नीतवान्। तत्र मन्त्रबलेन तां कन्यकां कृतवान्। याज्ञवल्क्यस्य अपत्यानि न आसन्, अतः तां कन्यकां स्वपुत्रीम् इव पालितवान् सः। कालान्तरे सा कन्यका विवाहयोग्या जाता। याज्ञवल्क्यः सूर्येण सह तस्याः विवाहं कारयितुम् इष्टवान्। अतः सः पुत्रीं पृष्टवान्, भवती किं सूर्यं परिणेष्यति इति। तदा सा उक्तवती, अहं सूर्यस्य तापं सोढुं न शक्नोमि, अतः इतोपि
उत्तमम् अन्यं वरं भवान् सूचयतु इति। ऋषिः सूर्यम् एव पृष्टवान्, भगवन्, भवतः अपेक्षया उत्तमः वरः कः इति। सूर्यः उक्तवान्, मेघः माम् आच्छाद्य तिष्ठति, सः मम अपेक्षया बलवान् योग्यः चापि इति। ऋषिः मेघम् आहूतवान्, पुनः पुत्रीं पृष्टवान्, भवती एतं परिनेष्यति किम् इति। सा उक्तवती, एतस्य वर्णः कृष्णः, अतः एषः मास्तु, इतोपि उत्तमं वरं भवान् सूचयतु इति। ऋषिः मेघं पृष्टवान्, मेघः उक्तवान्, वायुः सहस्रधा मम विभागं करोति, अतः सः एव मम अपेक्षया बलवान् इति। ऋषिः वायुम् आहूतवान्, परन्तु पुत्री वायुम् अपि न अङ्गीकृतवती। इतोपि बलवान् कः अस्ति इति पृष्टवती। अहं पर्वतं कम्पयितुं न शक्नोमि, अतः पर्वतः एव बलवान् इति वायुः उक्तवान्। अनन्तरं ऋषिः पर्वतम् आहूतवान्, परन्तु पर्वतः उक्तवान्, यद्यपि अहं बलवान् तथापि मूषिकः मम शरीरे सर्वत्र पिलं करोति, अतः मूषिकः एव मम अपेक्षया बलवान् इति। ऋषिः मूषिकम् आहूतवान्, पुत्रीं पृष्टवान्, भवती एतं परिनेष्यति किम् इति। सा सन्तोषेण अङ्गीकृतवती। अनन्तरं ऋषिः तां मूषिकां कृत्वा मूषकेण सह तस्याः विवाहं कारितवान्। कथा समाप्ता। एकादशी कथा। मूर्खम् उद्दिश्य उपदेशः। कश्चन पर्वतः आसीत्, तत्र बहवः वानराः वसन्ति स्म। कदाचित् हेमन्तसमयः सम्प्राप्तः। सर्वत्र वातावरणे अत्यन्तं शैत्यम् आसीत्, हिमपातः अपि भवति स्म। एतादृशं दुस्सहं शैत्यं सोढुम् अशक्ताः वानराः कम्पन्ते स्म। एकदा कश्चित् वानरः कुतश्चित् कानिचित् गुञ्जाफलानि आनीतवान्। तानि गुञ्जाफलानि अग्निकणसदृशानि आसन्। अतः वानराः चिन्तितवन्तः, एतान् अग्निकणान् मध्ये स्थापयित्वा परितः शुष्कानि पर्णानि स्थापयित्वा फुत्कारं कुर्मः चेत् अग्निः उत्पद्यते, तेन वयं शैत्यपीडां दूरीकर्तुं शक्नुमः इति। एवं चिन्तयित्वा ते गुञ्जाफलानि मध्ये स्थापयित्वा परितः पर्णानि स्थापितवन्तः, फुत्कारं कर्तुम् आरब्धवन्तः, परन्तु महता प्रयत्नेन अपि अग्निः न उत्पन्नः। सूचीमुखः नाम पक्षी एतत् सर्वं पश्यन् आसीत्। वानराणां वृथा प्रयासं दृष्ट्वा सः उक्तवान्, भोः मूर्खाः, एते अग्निकणाः न, अपि तु एतानि गुञ्जाफलानि। भवन्तः किमर्थं व्यर्थश्रमम् अनुभवन्ति? कुत्रापि गुहायां निर्वातप्रदेशः अस्ति वा इति अन्विषन्तु, तत्र गत्वा तिष्ठन्तु इति। तेषु एकः वृद्धः वानरः आसीत्। सः सूचीमुखम् उक्तवान्, अरे मूर्ख, किं करणीयं किं न करणीयम् इति वयं सम्यक् जानीमः। भवतः उपदेशः न अपेक्षितः, मौनेन इतः गच्छतु इति। परन्तु सूचीमुखः तस्य वाक्यम् अनादृत्य पुनः वृथाश्रमम् अनुभवन्ति भवतः इति वक्तुम् आरब्धवान्। सूचीमुखस्य उपदेशेन कुपितः कश्चन वानरः तं पक्षयोः गृहीत्वा शिलातले घट्टितवान्। तेन घट्टनेन सूचीमुखः मृतः। अतः मूर्खम् उद्दिश्य उपदेशः अस्माकं विनाशाय एव भवति। कथा समाप्ता। द्वादशी कथा। जातिस्वभावः। कस्मिंश्चित् वने कश्चन सिंहः पत्न्या सह वसति स्म। कालान्तरे तस्य पत्नी पुत्रद्वयं प्रसूतवती। सिंहः प्रतिदिनं मृगां मारयित्वा मांसम् आनीय पत्नीपुत्रेभ्यः ददाति स्म। एकदा सिंहः मृगन्वेषणार्थं वने अटति स्म। तत्र सः एकं शृगालशिशुं दृष्टवान्। करुणया तं शिशुम् आनीय सः पत्न्याः हस्ते दत्तवान्। सा अपि तं शिशुं मारयितुं न इष्टवती, अतः तं वात्सल्येन स्वपुत्रम् इव पालितवती। स्वपुत्राभ्यां यथा आहारादिकं ददाति तथा शृगालशिशवे
अपि ददाति स्म सा। अतः ते त्रयः अपि परस्परं भेदं न जानन्ति स्म। एवमेव ते प्रवृद्धाः। कदाचित् ते त्रयः अपि वने अटन्ति स्म। तत्र एकः गजः आगतः। गजं दृष्ट्वा सिंहपुत्रौ आक्रमणं कर्तुं सिद्धौ। तदा शृगालपुत्रः, भोः, एषः गजः अस्माकं कुलस्य शत्रुः, अतः तस्य पुरतः न गन्तव्यम् इति उक्त्वा ततः गृहं प्रति पलायनं कृतवान्। तं दृष्ट्वा निरुत्साहेन सिंहपुत्रौ अपि गृहम् आगतवन्तौ। अनन्तरं तौ भ्राता गजं दृष्ट्वा भीत्या पलायनं कृतवान् इति पितरम् उक्तवन्तौ। सिंहः तत् श्रुत्वा कुपितः। सः, भवद्भ्यां सिंहकुलस्य एव उपमाननं कृतम् इति पुत्रौ निन्दितवान्। सिंही शृगालपुत्रम् एकान्ते उक्तवती, भोः पुत्र, पुनः कदापि भवान् भवतः भ्रात्रोः उत्साहभङ्गं मा करोतु इति। तदा कुपितः शृगालपुत्रः उक्तवान्, अम्ब, किमहं शौर्येण रूपेण वा ताभ्यां हीनः? किमर्थं तौ माम् उपहसतः इति। सिंही मनसि एव हसित्वा तम् उक्तवती, शूरोऽसि कृतविद्योऽसि दर्शनीयोऽसि पुत्रक, यस्मिन् कुले त्वमुत्पन्नो गजस्तत्र न हन्यते। भवान् शूरः अस्ति, भवता विद्याभ्यासः अपि कृतः, भवान् सुन्दरः अपि अस्ति, तथापि भवान् वस्तुतः शृगालपुत्रः। अहं करुणया भवन्तं मम पुत्रमिव पालितवती, परन्तु भवतः शृगालकुले जाताः गजं मारयितुं शक्ताः न भवन्ति। भवान् शृगालपुत्रः इति मम पुत्रौ यदि जानीतः तर्हि भवन्तं मारयिष्यतः एव। अतः ततः पूर्वमेव भवान् इतः गत्वा स्वजातीयैः शृगालैः सह वासं करोतु इति। तत् श्रुत्वा शृगालपुत्रः लज्जया ततः गतवान्। कथा समाप्ता। पञ्चतन्त्रकथाः। त्रयोदशी कथा। पृच्छकः ब्राह्मणः। कस्मिंश्चित् अरण्ये चन्द्रकर्मा नाम राक्षसः वसति स्म। कदाचित् कश्चित् ब्राह्मणः तत् अरण्यम् आगतवान्। राक्षसः तं दृष्टवान्। शीघ्रं तस्य स्कन्धम् आरुह्य उपविश्य सः उक्तवान्, भोः ब्राह्मण, अग्रे गच्छतु भवान् इति। भीतः ब्राह्मणः अग्रे गतवान्। गमनसमये ब्राह्मणः दृष्टवान् यत् राक्षसस्य पादद्वयं कमलम् इव कोमलम् अस्ति इति। तद्दृष्ट्वा विस्मितः सः राक्षसं पृष्टवान्, भोः, भवतः पादद्वयं कथम् एवं कोमलम् अस्ति इति। राक्षसः उक्तवान्, मम एकं व्रतमस्ति, अहं कदापि आर्द्रपादः भूमिं न स्पृशामि, अतः एव पादद्वयं तथा अस्ति इति। अनन्तरं ब्राह्मणः राक्षसात् आत्मनः मोक्षोपायं चिन्तयन् अग्रे अगच्छत्। किञ्चित् कालानन्तरम् एकः सरोवरः दृष्टः। तदा राक्षसः, भोः ब्राह्मण, अहं स्नानं देवतार्चनं च कृत्वा आगच्छामि, तावत् भवता अत्रैव स्थातव्यम् इति उक्त्वा ब्राह्मणस्य स्कन्धतः अतीव अवतीर्य सरोवरं गतवान्। तदा ब्राह्मणः, एषः राक्षसः स्नानं देवतार्चनं च कृत्वा मां निश्चयेन खादिष्यति, अतः इदानीम् एव मया इतः धावनीयम्। व्रतभङ्गभयात् राक्षसः माम् अनुसर्तुं न शक्नोति इति चिन्तयित्वा ततः वेगेन धावितवान्। राक्षसः धावन्तं तं दृष्ट्वा अपि व्रतभङ्गभयात् ग्रहीतुं न अनुधावितवान्। एवं ब्राह्मणस्य प्राणाः रक्षिताः। पृच्छकेन सदा भाव्यं पुरुषेण विजानता राक्षसेन्द्रगृहीतोऽपि
प्राणान्मुक्तो द्विजः परा। कथा समाप्ता। चतुर्दशी कथा। क्षतचिह्नाङ्कितः कुलालः। कस्मिंश्चित् ग्रामे कश्चन कुलालः वसति स्म। सः प्रतिदिनं घटान् करोति। कदाचित् कार्यमग्नः कुलालः अकस्मात् पार्श्वे स्थितस्य घटस्य उपरि एव पतितः। सः घटः भङ्गः अभवत्। घटस्य एकेन खण्डेन कुलालस्य ललाटे महान् क्षतः जातः। रक्तस्रावः अपि जातः। अनन्तरम् औषधोपयोगेन क्षतः उपशान्तः जातः। परन्तु ललाटे क्षतचिह्नं तथैव स्थितम्। कालान्तरे तस्मिन् देशे क्षामः आगतः। ग्रामस्थाः जनाः अन्यं देशं गतवन्तः। कुलालः अपि ग्रामं परित्यज्य अन्यं देशं गतवान्। तत्र कस्यापि महाराजस्य सेवकः अभवत्। महाराजः कुलालस्य ललाटे स्थितं क्षतचिह्नं दृष्ट्वा चिन्तितवान्, निश्चयेन एषः कश्चित् वीरपुरुषः स्यात्। युद्धसमये एतस्य ललाटे एवं क्षतं जातः स्यात् इति। अतः सः कुलालस्य सम्माननं कृत्वा स्वयम् अन्यां राजपुत्राम् इव एतम् अपि आदरेण अपश्यत्। परन्तु अन्ये राजपुत्राः एतस्य विषये असूयां प्रकटयन्ति स्म। कदाचित् अन्यदेशस्य महाराजः एतस्य महाराजस्य उपरि आक्रमणं कृतवान्। तदा महाराजः चिन्तितवान्, मम आस्थाने नूतनः वीरपुरुषः यः आगतः अस्ति तं युद्धार्थं प्रेषयिष्यामि। सः स्वशत्रुराजं निश्चयेन जेष्यति इति। अनन्तरं सः एकान्ते कुलालं पृष्टवान्, भोः वीरपुरुष, कस्मिन् युद्धे भवतः एवं क्षतः जातः इति। तदा कुलालः उक्तवान्, महाराज, अहं कश्चन कुलालः, न तु वीरपुरुषः। मम ललाटे स्थितः क्षतः शस्त्रप्रहारेण न जातः, अपि तु घटस्य उपरि पतनेन जातः इति। तदा राजा उक्तवान्, अरे धूत, भवतः ललाटे स्थितेन क्षतचिह्नेन अहं वञ्चितः। अस्तु, तथापि भवन्तं न दण्डयामि। भवान् शीघ्रमेव इतः गच्छतु। यदि भवान् कुलालः इति अन्ये राजपुत्राः जानन्ति, तर्हि ते भवन्तम् उपहसिष्यन्ति, मारयिष्यन्ति च। तत्पूर्वमेव इतः गच्छतु इति। लज्जितः कुलालः ततः धावितवान्। कथा समाप्ता। पञ्चदशी कथा। दुराशा। पूर्वं कस्मिंश्चित् ग्रामे हरिदत्तः नाम ब्राह्मणः आसीत्। सः कृषिकार्यं करोति स्म। परन्तु दुर्दैववशात् तस्य क्षेत्रे फलसमृद्धिः एव न भवति स्म। कदाचित् हरिदत्तः क्षेत्रे कार्यं कुर्वन् आसीत्। तदा सः समीपे विद्यमानस्य वाल्मीकस्य उपरि स्थितम् एकं सर्पं दृष्टवान्। सः चिन्तितवान्, एषः सर्पः मम क्षेत्रपालः स्यात्। एतत् अजाननम् अहम् एतावत्पर्यन्तम् एतस्य पूजां न कृतवान्। अतः एव मम कृषिकार्यं निष्फलं भवति। इतः परम् अहम् एतं पूजयिष्यामि इति। एवं चिन्तयित्वा हरिदत्तः कुतश्चित् किञ्चित् क्षीरम् आनीय पात्रे स्थापयित्वा वाल्मीकस्य समीपम् आगत्य उक्तवान्, भोः क्षेत्रपाल, भवान् अत्रैव अस्ति इति अहम् एतावत्पर्यन्तं न ज्ञातवान्, अतः पूजां न कृतवान्, क्षम्यताम् इति। अनन्तरं पात्रं तत्रैव
तत्रैव स्थापयित्वा गृहम् आगतवान्। अनन्तरदिने तत्र यदा गतं तदा पात्रे एकः दीनारः आसीत्। सः तं दीनारं स्वीकृतवान्। ततः आरभ्य सः एवमेव प्रतिदिनं क्षीरं समर्पितवान्। एकं दीनारं प्रतिदिनं प्राप्तवान् च। एवमेव कानिचन दिनानि अतीतानि। कदाचित् हरिदत्तः ग्रामान्तरं गतवान्। गमनसमये सः क्षेत्रपालस्य पूजां कर्तुं स्वपुत्रं सूचयित्वा गतवान्। सः पुत्रः वाल्मीकसमीपे गत्वा क्षीरं स्थापयित्वा आगतवान्। अनन्तरदिने दीनारं प्राप्तवान्। दीनारं दृष्ट्वा सः चिन्तितवान्, निश्चयेन एतस्मिन् वाल्मीके प्रभूतं दीनाराः सन्ति। अतः एतं सर्पं मारयित्वा सर्वान् दीनारान् स्वीकरोमि इति। अनन्तरदिने क्षीरदानसमये सः दण्डेन सर्पं ताडितवान्। सर्पः रोषेण तं दृष्टवान्। तेन सः पुत्रः मृतः। एवं सः मूर्खपुत्रः दुराशया स्वयमेव नष्टः। कथा समाप्ता। पञ्चतन्त्रकथाः। षोडशी कथा। कपोतस्य अतिथिसत्कारः। कश्चन व्याधः आसीत्। सः अतीव दुष्टः निष्करुणः च। एकदा सः वनं गतवान्। तत्र जालं प्रसारितवान्। एका कपोता जाले पतिता। तां कपोतां पञ्जरे स्थापयित्वा व्याधः अग्रे गतवान्। तदा अकस्मात् महती वृष्टिः आरब्धा। महता वेगेन वायुः वाति स्म अपि। भीतिः व्याधः आश्रयम् अन्विष्यन् कस्यचित् महावृक्षस्य अधः आगतवान्। सः उक्तवान्, भोः, अत्र यः वासं करोति तम् अहं शरणं गतः अस्मि। सः मां रक्षतु इति। तस्मिन् वृक्षे कश्चन कपोतः वासं करोति स्म। सः एव व्याधेन गृहीतायाः कपोतायाः पतिः आसीत्। कपोतः व्याधस्य पञ्जरे स्थितां पत्नीं दृष्टवान्। तदा सा कपोता पतिम् उक्तवती, भोः कान्त, इदानीम् एषः व्याधः शीतार्तः क्षुधार्तः च सन् अस्माकं गृहम् आगतवान् अस्ति। एतस्य सत्कारः भवता करणीयः। व्याधः मां बद्धवान् इति भवान् मा चिन्तयतु। एतस्य सत्कारं करोतु इति। पत्न्याः वचनं कपोतः अङ्गीकृतवान्। सः अङ्गारकम् आनीय शुष्कैः पर्णैः अग्निं ज्वालितवान्। व्याधम् उक्तवान्, भोः व्याध, एतेन अग्निना भवान् स्वस्य शीतबाधां दूरीकरोतु इति। अनन्तरं कपोतः चिन्तितवान्, एषः व्याधः मम अतिथिः अस्ति। एषः इदानीं बुभुक्षितः अस्ति। एतस्मै दातुं कोऽपि आहारः अत्र नास्ति। किं करोमि इति। एवं चिन्तयित्वा सः व्याधम् उक्तवान्, भोः अतिथिमहाशय, भवान् एकं क्षणं तिष्ठतु। इदानीं भवते आहारं सिद्धं कृत्वा ददामि इति। अनन्तरं कपोतः स्वयम् अग्निं प्रविष्टवान्। मम मांसं व्याधः खादतु इति तस्य आशयः आसीत्। कपोतस्य त्वगं दृष्टवतः व्याधस्य लज्जा जाता। सः करुणया कपोतं पञ्जरतः बन्धविमुक्तां कृतवान्। तदा पतिविरह पीडिता कपोता अपि अग्निं प्रविष्टवती। एतद् दृष्टवतः व्याधस्य मनसः परिवर्तनं जातम्। एतादृशाः पक्षिणः अपि धर्माचरणं कुर्वन्ति। अहं तु अन्वेषां प्राणानाम् अपहरणं कुर्वन् अधर्मेण जीवामि। एतत् अनुचितम् इति चिन्तयित्वा सः व्याधः अपि अग्निं प्रविश्य प्राणार्पणं कृतवान्। अनन्तरं ते त्रयः अपि स्वर्गं गतवन्तः। कथा समाप्ता। सप्तदशी कथा। चत्वारः मूर्खपण्डिताः।
कस्मिंश्चित् ग्रामे 4 स्नेहिताः आसन्। तेषु 3 शास्त्रेषु पारङ्गताः, परन्तु बुद्धिरहिताः। अपरः तु शास्त्रं किमपि न जानाति, परन्तु बुद्धिमान्। एकदा ते चिन्तितवन्तः, देशान्तरं गत्वा महाराज्यस्य पुरतः अस्माकं पाण्डित्यं प्रदर्श्य धनसम्पादनं करणीयम् इति। एवं चिन्तयित्वा ते देशान्तरं प्रस्थिताः। मार्गे ते एकस्य मृतसिंहस्य अस्थीनि दृष्टवन्तः। तदा प्रथमः उक्तवान्, भोः सुहृदः, अस्माकं विद्यायाः परीक्षां कर्तुम् एषः उत्तमः अवसरः। वयम् एतं सिंहं जीवसहितं करवाम इति। अनन्तरं सः सिंहस्य अस्थीनि योग्येन क्रमेण योजितवान्। द्वितीयः तत्र रक्तमांसचर्मादिकं संयोजितवान्। तृतीयः यदा तस्य जीवदानं कर्तुम् उद्युक्तः तदा शास्त्रज्ञानरहितः चतुर्थः उक्तवान्, भोः, यदि एषः सिंहः जीवितः भवेत् तर्हि अस्मान् मारयेत्, अतः तस्य जीवदानं न करणीयम् इति। तदा तृतीयः उक्तवान्, मूर्ख, मया अपि मम विद्यायाः परीक्षा करणीया अस्ति, अतः अहं जीवदानं करोमि एव इति। तदा चतुर्थः, तर्हि भवान् एकं क्षणं तिष्ठतु, अहं वृक्षम् आरोहामि इति उक्त्वा एकं वृक्षम् आरूढवान्। तृतीयः सिंहस्य जीवदानं कृतवान्। तदा स जीवतां गतः सः सिंहः 3 अपि पण्डितान् मारितवान्। तृप्त्या ततः निर्गतः च। अनन्तरं चतुर्थः वृक्षतः अवतीर्य ग्रामम् आगतवान्। अतः पण्डिताः वदन्ति, विद्यायाः अपेक्षया बुद्धिः एव गरीयसी इति। कथा समाप्ता। 18 कथा। कीलोत्पाटी वानरः। कस्मिंश्चित् नगरे कश्चन धनिकः आसीत्। सः एकं देवालयं निर्मापयितुम् इष्टवान्। तदर्थं बहूनि वस्तूनि अपेक्षितानि आसन्। कर्मकराः तेषां सङ्ग्रहणम् आरब्धवन्तः। केचन कर्मकराः काष्ठखण्डान् आनेतुम् अरण्यं गतवन्तः। ते तत्र एकं महावृक्षं छित्त्वा पातितवन्तः। क्रकचेन तस्य विदारणम् आरब्धवन्तः। यदा अर्धभागस्य विदारणं समाप्तं तदा तेषां बुभुक्षा जाता। अतः ते अर्धविदीर्णस्य काष्ठखण्डस्य मध्ये एकं कीलकं संयोज्य आहारार्थं नगरं गतवन्तः। तदा एकः वानरः तत्र आगतः। अर्धविदीर्णं काष्ठखण्डं दृष्टवतः तस्य कुतूहलं जातम्। सः तत् कीलकम् उत्पाटयितुं प्रयत्नम् अकरोत्, परन्तु न शक्तम्। ततः सः तस्य काष्ठखण्डस्य मध्ये भागे सम्यक् उपविष्टवान्। तन्मध्ये योजितं कीलकं महता प्रयत्नेन उत्पाटितवान्। कीलकं तु बहिः आगतम्, परन्तु तन्मध्ये लङ्गं वानरस्य पादद्वयम् अपि भग्नम्। वेदनया पीडितः सः वानरः तत्रैव मृतः। अकर्तव्येषु व्यापारं यो नरः कर्तुमिच्छति अवश्यं विपदं याति कीलोत्पाटीव वानरः। कथा समाप्ता। पंचतन्त्रकथाः। 19 कथा। यद्भविष्यो विनश्यति। कस्मिंश्चित् जलाशये अनागतविधाता प्रत्युत्पन्नमतिः यद्भविष्यः चेति 3 मीनाः आसन्। ते स्वीयैः अनुचरैः सह सुखेन जीवन्ति स्म। एकदा केचन धीवराः तस्य जलाशयस्य समीपम् आगतवन्तः। तदा सायङ्कालसमयः। जलाशयं दृष्ट्वा धीवराः परस्परम् उक्तवन्तः,
एतस्मिन् जलाशये बहवः मीनाः तु सन्ति, परन्तु इदानीं तेषां ग्रहणं कष्टकरम्। अतः वयं श्वः प्रातःकाले अत्र आगत्य एतानि गृहीष्यामः इति। अनन्तरं ते ततः गतवन्तः। धीवराणां सम्भाषणं श्रुत्वा अनागतविधाता उक्तवान्, भोः, धीवराणां वचनं श्रुतं किल? ते श्वः आगमिष्यन्ति। अत्र स्थास्यामः चेत् अवश्यम् अस्माकं मरणं भविष्यति। अतः वयम् इदानीम् एव अन्यं जलाशयं गच्छाम इति। प्रत्युत्पन्नमतिः उक्तवान्, सत्यं, शीघ्रमेव अन्यत्र गच्छाम इति। परन्तु यद्भविष्यः एतत् श्रुत्वा उच्चैः हसितवान्। उक्तवान् च, भोः, भवतोः बुद्धिः एव नास्ति। कस्यचित् धीवरस्य वचनेन एतम् उत्तमं जलाशयं परित्यज्य किमर्थं गच्छेम? एतत् न उचितम्। अस्माकम् आयुः अस्ति चेत् अत्र तिष्ठेम चेदपि जीवेम एव। आयुः नास्ति चेत् अन्यत्र गच्छेम चेदपि अस्माकं मरणं भविष्यति एव। अहं तु कुत्रापि न गच्छामि। भवन्तः यथा इच्छा तथा कुर्वन्तु इति। तदनन्तरम् अनागतविधाता प्रत्युत्पन्नमतिः च रात्रौ एव ततः अन्यं जलाशयं गतवन्तौ। प्रातःकाले ते धीवराः तत्र आगतवन्तः। तस्मिन् जलाशये स्थितान् सर्वान् अपि मीनान् ते गृहीतवन्तः। यद्भविष्यः अपि तैः गृहीतः, मारितः च। अनागतविधाता च प्रत्युत्पन्नमतिस्तथा द्वावेतौ सुखमेधेते यद्भविष्यो विनश्यति। कथा समाप्ता। 20तमी कथा। लुब्धः शृगालः। कश्चन व्याधः आसीत्। सः एकदा मृगयार्थं वनं गतवान्। बहुकालान्तरं सः एकं वराहं दृष्टवान्। तं लक्ष्यीकृत्य सः बाणप्रयोगं कृतवान्। वराहस्य शरीरे महान् व्रणः जातः। व्रणितः वराहः कोपेन व्याधस्य उपरि आक्रमणं कृतवान्। स्वीयाभिः तीक्ष्णाभिः दंष्ट्राभिः तस्य शरीरं विदीर्णतवान्। तेन व्याधः मृतः। बाणप्रहारवेदनया वराहः अपि मृतः। तस्मिन् एव वने कश्चन शृगालः आसीत्। सः अतीव लुब्धः। सः शृगालः आहारान्वेषणं कुर्वन् तत्र एव आगतवान्। व्याधस्य वराहस्य च मृतं शरीरं सः दृष्टवान्। तद्दृष्ट्वा सः चिन्तितवान्, अद्य मम दैवम् अनुकूलम् अस्ति। यथेष्टम् आहारः विनायासं लब्धः। एषः आहारः बहुदिनानां कृते पर्याप्तः भविष्यति। अतः प्रतिदिनम् अपि किञ्चिदेव खादामि इति। अनन्तरं सः व्याधस्य शरीरं परिशीलितवान्। तस्य शरीरस्य पार्श्वे चापः पतितः आसीत्। चापे चर्मनिर्मिता रज्जुः बद्धा आसीत्। तद्दृष्ट्वा शृगालः, अद्य एतां चर्मणः रज्जुं खादामि, अन्यत् सर्वं पश्चात् खादामि इति चिन्तितवान्। चापस्य एकां कोटिं मुखे स्थापयित्वा सः दन्तैः रज्जुं जग्धवान्। परन्तु यदा रज्जुः भग्ना तदा चापस्य कोटिः शृगालस्य मस्तकं विदीर्य बहिः आगता। शृगालः तया वेदनया तत्क्षणे एव मृतः अभवत्। कथा समाप्ता। 21तमी कथा। मूर्खमण्डलम्। कस्मिंश्चित् अरण्ये कश्चन महावृक्षः आसीत्। तत्र सिन्धुकः नाम पक्षी वासं करोति स्म। तस्य पुरीषे सुवर्णम् उत्पद्यते स्म। एकदा कश्चन व्याधः तत् अरण्यं गतवान्। तदा पक्षिणा तस्य पुरतः एव पुरीषोत्पर्जनं कृतम्। पुरीषे स्थितं सुवर्णं दृष्टवतः व्याधस्य आश्चर्यं जातम्। सः चिन्तितवान्, जन्मनि
एतावत्पर्यन्तम् अहम् एतादृशं विचित्रपक्षिणं न दृष्टवान्। अहो, एतस्य पुरीषे सुवर्णम् उत्पद्यते इति। सः जालं प्रसार्य तं पक्षिणं गृहीतवान्, पञ्जरे स्थापितवान् च। पुनः एतेन पक्षिणा अहं किं करोमि? एतादृशः विचित्रः पक्षी महाराज्यस्य समीपे एव भवेत्, अतः महाराज्याय एव एतं पक्षिणम् उपायनीकरोमि इति चिन्तयित्वा सः नगरं गतवान्। महाराजं दृष्ट्वा उक्तवान् च, महाराज, एषः कश्चन विचित्रः पक्षी, एतस्य पुरीषे सुवर्णम् उत्पद्यते इति। महाराजः अतीव सन्तुष्टः। सः सेवकान् उक्तवान्, भोः सेवकाः, एतं पक्षिणं जागरूकतया रक्षन्तु, व्याधाय प्रभूतं पारितोषिकं यच्छन्तु इति। तदा मन्त्री महाराज्यम् उक्तवान्, महाराज, एषः व्याधः असत्यं वदति, कदाचित् वा पक्षिपुरीषे सुवर्णम् उत्पद्यते किम्? एतत् असत्यमेव। व्याधस्य वचने विश्वासः न करणीयः। एतं पक्षिणं पञ्जरतः विमोचयन्तु इति। सेवकाः मन्त्रिवचनानुसारं पञ्जरद्वारम् उद्घाटितवन्तः। पक्षी पञ्जरतः उड्डीय राजभवनस्य उन्नते द्वारे उपविष्टवान्। तत्र सः पुरीषोत्सर्जनं कृतवान्। तत् पुरीषं सुवर्णमयम् आसीत्। राजादयः आश्चर्येण तत् दृष्टवन्तः। तदा पक्षी चिन्तयति, मूर्खः अहं व्याधस्य जाले पतितः। मूर्खव्याधः मां महाराज्याय दत्तवान्। सः मूर्खः महाराजः मूर्खस्य मन्त्रिणः वचनानुसारं मां बन्धविमुक्तं कृतवान्। एवं समग्रं जगत् एव मूर्खमण्डलम् इति। पूर्वं तावदहं मूर्खः, द्वितीयः पाशबन्धकः, ततो राजा च मन्त्री च सर्वं हि मूर्खमण्डलम्। कथा समाप्ता। पञ्चतन्त्रकथाः। 22तमी कथा। दुराशापीडितः नापितः। पूर्वं पाटलीपुत्रनगरे मणिभद्रः नाम श्रेष्ठी आसीत्। कालान्तरे विधिवशात् सः अतीव निर्धनः जातः। दारिद्र्येण अत्यन्तं खिन्नः सः प्राणत्यागं करोमि इति निश्चितवान्। परन्तु तस्मिन् दिने सः एकं स्वप्नं दृष्टवान्। स्वप्ने कश्चन क्षपणकः तेन दृष्टः। सः क्षपणकः उक्तवान्, भोः मणिभद्र, अहं भवतः पूर्वजैः सम्पादितः निधिः। मम नाम पद्मनिधिः इति। अहं भवतः गृहम् आगन्तुमिच्छामि। प्रातः क्षपणकरूपेण तत्र आगमिष्यामि। भवान् दण्डेन मम शिरसि ताडयतु। अहं तदा कनकमयः भूत्वा अक्षय्यः भविष्यामि इति। अनन्तरं मणिभद्रः जागरितः। अनन्तरदिने प्रातः स्वप्नोक्तरीत्या एकः क्षपणकः गृहम् आगतवान्। मणिभद्रः अपि दण्डेन तं क्षपणकं शिरसि ताडितवान्। क्षपणकः कनकमयः भूत्वा भूमौ पतितवान्। मणिभद्रः सर्वं कनकं गृहस्य अन्तः नीतवान्। अत्रान्तरे कश्चित् नापितः तत्र आगतवान्। सः प्रवृत्तं सर्वमपि दृष्टवान्। एतत् ज्ञात्वा मणिभद्रः नापितं गृहस्य अन्तः आहूय, मित्र, अत्र इदानीं भवता यद् दृष्टं तद् अन्यत्र कुत्रापि न वक्तव्यम् इति उक्तवान्। तस्मै उपायनरूपेण किञ्चित् धनमपि दत्तवान् सः। नापितः स्वगृहं गत्वा चिन्तितवान्, क्षपणकान् दण्डेन ताडयामः चेत् तेषां कनकमयत्वं सेत्स्यति इति तु निश्चितम्। अतः अहमपि तथैव करोमि इति। अनन्तरं प्रातःकाले नापितः क्षपणकविहारं गतवान्। तत्रत्यान् सर्वान् अपि क्षपणकान्, भवन्तः अद्य मध्याह्ने भोजनार्थं मम गृहम् आगच्छन्तु इति प्रार्थितवान्। क्षपणकाः अङ्गीकृतवन्तः। माध्याह्ने गृहम् आगतवन्तः अपि। नापितः
द्वारं पिधाय दण्डेन तेषां शिरसि ताडनम् आरब्धवान्। क्षपणकाः भीत्या कोलाहलं कृतवन्तः। कोलाहलं श्रुत्वा राजभटाः आगतवन्तः। ते नापितं न्यायालयं नीतवन्तः। तत्र न्यायाधिकारी नापितं पृष्टवान्, किमर्थं भवान् क्षपणकान् ताडितवान् इति। नापितः मणिभद्रस्य गृहे दृष्टं सर्वमपि उक्तवान्। न्यायाधिकारी मणिभद्रम् आहूय तस्य मुखात् सर्वं वृत्तान्तं ज्ञातवान्। अनन्तरं दुराशापीडितं तं नापितं शूलम् आरोपितवान् च। कथा समाप्ता। 23तमी कथा मन्दः मन्थरकः। कस्मिंश्चित् ग्रामे मन्थरकः नाम तन्तुवायः आसीत्। सः प्रतिदिनं वस्त्रं वयति स्म। कदाचित् तस्य वयनयन्त्रस्य काष्ठनिर्मितः दण्डः भग्नः। नूतनदण्डम् आनेतुं मन्थरकः परशुं गृहीत्वा अरण्यं गतवान्। तत्र सः एकम् उत्तमं वृक्षं दृष्टवान्। तं कर्तयितुं सः परशुप्रयोगं कृतवान्। तस्मिन् वृक्षे काचित् देवता वसति स्म। सा मन्थरकम् उक्तवती, भोः, एषः वृक्षः मम आश्रयस्थानम् अस्ति, अतः भवान् एतं मा कर्तयतु। अहं भवते एकं वरं ददामि, भवान् यदिच्छति तत् याचतु इति। मन्थरकः अहं चिन्तयित्वा वदामि इति उक्तवान्। अनन्तरं सः मित्रस्य नापितस्य गृहं गतवान्। तं पृष्टवान्, भोः मित्र, देवता वरं दातुं सज्जा अस्ति, कं वरं याचानि इति। नापितः उक्तवान्, भवान् राज्यं याचतु, तेन महाराज्यत्वं प्राप्यते। अहं भवतः मन्त्री भविष्यामि इति। अस्तु इति उक्त्वा मन्थरकः गृहम् आगतवान्। पत्नीं पृष्टवान्, प्रिये, देवता वरं ददाति, नापितः वदति राज्यं याचतु इति, किं याचानि इति। सा उक्तवती, नापितः मूर्खः, सः किमपि न जानाति। राज्यस्य निर्वहणे बहु कष्टं भवति, अतः राज्यं मास्तु। इदानीं भवान् प्रतिदिनम् एकं वस्त्रं वयति किल, तेन अस्माकं दैनन्दिनव्यवार्थम् अपेक्षितं धनं लभ्यते। भवान् देवताम् अन्यत् बाहुद्वयं द्वितीयं शिरः च याचतु, तदा भवान् प्रतिदिनं वस्त्रद्वयं कर्तुं शक्नोति। एकस्य वस्त्रस्य धनं दैनन्दिनोपयोगार्थं भवति, द्वितीयस्य धनं सङ्ग्रहीतुं शक्यते, तदा वयं सुखेन जीवितुं शक्नुयाम इति। मन्थरकः एतत् अङ्गीकृतवान्। सः वनं गत्वा देवतां याचितवान्, भगवति, मह्यम् अन्यत् बाहुद्वयं द्वितीयं शिरः च ददातु इति। देवता तथास्तु इति उक्तवती। तत्क्षणमेव मन्थरकस्य अन्यत् बाहुद्वयं द्वितीयं शिरः च उत्पन्नम्। सः सन्तोषेण ग्रामम् आगतवान्, परन्तु जनाः विचित्राकारं तं दृष्ट्वा एषः राक्षसः इति मत्वा दण्डेन ताडयित्वा तं मारितवन्तः। कथा समाप्ता। 24तमी कथा उपकारी चोरः। कस्मिंश्चित् नगरे कश्चन चोरः आसीत्। सः चौर्ये अतीव निपुणः। एकदा 4 पण्डिताः तद् नगरम् आगतवन्तः। पण्डितानां सविधे अधिकं धनम् आसीत्। तद् धनम् अपहरणीयम् इति चोरः चिन्तितवान्। अतः सः तेषां स्नेहं सम्पादितवान्। किन्तु पण्डिताः सर्वं धनं दत्त्वा बहुमूल्यानि रत्नानि क्रीतवन्तः। तानि रत्नानि कोशे स्थापयित्वा ततः ते प्रस्थितवन्तः। तदा चोरः चिन्तितवान्, अहम् अपि एतैः सह गच्छामि। मार्गे कुत्रापि एतेषां वधं कृत्वा रत्नानि अपहरिष्यामि इति। अतः सः तान् उक्तवान्, भोः पण्डिताः, अहं भवद्भिः विना जीवितुं न शक्नोमि, अतः भवद्भिः सह एव आगच्छामि, कृपया अनुमतिं यच्छन्तु इति। पण्डिताः एतत् अङ्गीकृतवन्तः। अनन्तरं ते सर्वे ततः प्रस्थितवन्तः।
मार्गमध्ये अरण्यम् आसीत्। तत्र किराताः वासं कुर्वन्ति। किरातवसतौ कश्चन काकः आसीत्। सः विचित्रशक्तिमान्। मार्गे ये गच्छन्ति तेषां सविधे धनम् अस्ति चेत् सः जानाति, किरातान् सूचयति च। इदानीं पण्डितान् दृष्ट्वा काकः स्वभाषया किरातान् उक्तवान्, रे किराताः, धावन्तु, एतेषां पण्डितानां सविधे धनम् अस्ति, तद् भवन्तः वशीकुर्वन्तु इति। तदा पण्डिताः रत्नरक्षणार्थम् एकम् उपायं चिन्तितवन्तः। ते रत्नानि गीर्णवन्तः। किराताः काकस्य वचनं श्रुत्वा पण्डितान् बद्धवन्तः। तेषां वस्त्राणि निष्कास्य सर्वत्र अन्विष्टवन्तः, परन्तु धनं न लब्धम्। तदा किराताः उक्तवन्तः, भोः, धनमस्ति एव, तद् यच्छन्तु, नो चेत् सर्वेषां वधं कृत्वा चर्म विदार्य प्रत्यङ्गम् अन्वेषणं कुर्मः इति। किरातानां वचनं श्रुत्वा चोरः चिन्तितवान्, यदा एते पण्डितानां वधं कृत्वा शरीरे अन्वेषणं कुर्वन्ति तदा रत्नानि लभ्यन्ते, तदा मम शरीरे अपि रत्नं स्यात् इति ममापि वधं कुर्वन्ति एव। अतः अहं प्रथमं मम वधं कर्तुं वदामि। मम शरीरे तु रत्नं नास्ति। तद् ज्ञात्वा किराताः पण्डितान् मुञ्चन्ति। मम प्राणार्पणेन पण्डितानां रक्षणं भवतु इति। अनन्तरं सः उक्तवान्, भोः किराताः, अस्माकं सविधे धनं किमपि नास्ति, तथापि संशयः अस्ति चेत् मम वधं कृत्वा पश्यन्तु इति। किराताः चोरस्य वधं कृतवन्तः। शरीरे सर्वत्र अन्वेषणं कृतवन्तः, परन्तु कुत्रापि धनं न लब्धम्। तदा ते काकस्य वचनम् एव असत्यं स्यात् इति चिन्तयित्वा क्षमायाचनं कृत्वा तान् पण्डितान् सगौरवं ततः प्रेषितवन्तः। कथा समाप्ता। पञ्चतन्त्रकथाः। 25तमी कथा। क्रथनकस्य कथा। कस्मिंश्चित् वने मदोत्कटः नाम सिंहः वसति स्म। गजः, शृगालः, काकः च तस्य अनुचराः आसन्। एकदा क्रथनकः नाम उष्ट्रः तत् वनम् आगतवान्। तं दृष्ट्वा सिंहस्य अनुचराः उक्तवन्तः, प्रभो, भवान् तम् उष्ट्रं मारयतु, तस्य मांसं खादाम इति। सिंहः उक्तवान्, तथा न करणीयम्, सः अस्माकम् अतिथिः इति। सः उष्ट्रं स्वसमीपम् आहूय पृष्टवान्, भोः, भवान् कुतः आगतवान् इति। क्रथनकः उक्तवान्, अहं समीपग्रामातः आगतवान् इति। भवान् पुनः ग्रामं मा गच्छतु, अत्र एव निर्भयं वसतु इति सिंहः तम् उक्तवान्। क्रथनकः तदनुसारं वने निर्भयं वासम् आरब्धवान्। एकदा सिंहस्य अनारोग्यम् अभवत्। निश्शक्त्या सः चलितुम् अपि असमर्थः। अतः सः अनुचरान् उक्तवान्, भोः, भवन्तः किमपि मृगम् आनयन्तु, तं मारयित्वा तस्य मांसं खादाम इति। अनुचराः बहुधा अन्वेषणं कृतवन्तः, परन्तु कोऽपि मृगः तैः न लब्धः। ते चिन्तितवन्तः, कथञ्चित् एषः उष्ट्रः मारणीयः इति। अनन्तरं शृगालः सिंहस्य समीपम् आगत्य उक्तवान्, प्रभो, अन्यः मृगः न लब्धः, क्रथनकम् एव मारयाम किम् इति। तत् श्रुत्वा सिंहः क्रोधेन उक्तवान्, मूर्ख, पुनः भवान् एवं मा वदतु, अहं क्रथनकाय अभयं दत्तवान् अस्मि, सः न मारणीयः इति। अभयं दत्त्वा पुनः तस्य मारणं दोषाय एव, परन्तु सः एव यदि स्वामिकार्यार्थम् आत्मार्पणं कर्तुम् इच्छेत् तर्हि तस्य मारणे दोषः नास्ति एव इति शृगालः उक्तवान्। तर्हि यथा रोचते तथा करोतु भवान् इति उक्तवान् सिंहः। तदनन्तरं ते सर्वे अनुचराः क्रथनकेन सह पुनः सिंहस्य समीपम् आगतवन्तः। काकः सिंहमुक्तवान्, प्रभो, आहारार्थं कोऽपि मृगः न लब्धः, अतः भवान् मां खादित्वा स्वप्राणान् रक्षतु।
तेन मम अपि स्वर्गप्राप्तिः भविष्यति इति। तदा शृगालः भोः काक, भवतः शरीरे अत्यल्पं मांसम् अस्ति, तत् महाराजाय पर्याप्तं न भवति इति उक्त्वा सिंहम् उक्तवान्, प्रभो भवान् माम् एव खादतु इति। तदा गजः उक्तवान्, भवतः शरीरम् अपि अल्पम् एव, तदापि महाराजाय पर्याप्तं न भवति, अतः महाराजः मामेव खादतु, अहं स्वामिकार्यार्थं प्राणार्पणं करोमि, मम स्वर्गप्राप्तिः भवतु इति। एतत् सर्वं श्रुत्वा क्रथनकः सर्वे अपि मां खादतु इति सिंहं विज्ञापितवन्तः, परन्तु सिंहः किमपि न खादितवान्, अतः अहमपि तथा विज्ञापयामि, सिंहः माम् अपि न खादति इति चिन्तयित्वा उक्तवान्, प्रभो गजस्य मांसं खादितुं बहु कष्टं भवति, तत् जीर्णमपि न भवति, अतः भवान् मां खादतु इति। क्रथनकस्य वाक्यसमाप्तिः पूर्वमेव ते अनुचराः तस्य उपरि आक्रमणं कृतवन्तः, तं मारयित्वा सन्तोषेण तदीयं मांसं खादितवन्तः। कथा समाप्ता। 26तमी कथा। मूर्खः अनुचरः। कश्चन महाराजः आसीत्, तस्य प्रासादे कश्चन वानरः आसीत्। सः वानरः महाराजस्य अतीव विश्वासपात्रम् अनुचरः, अतः राजभवने सर्वत्र अपि तस्य प्रवेशः अनुमतः आसीत्। एकदा महाराजः अन्तःपुरे निद्रां कुर्वन्नासीत्, तदा वानरः तत्र आगतवान्। सः निद्राङ्गतस्य महाराजस्य समीपं गत्वा व्यजनेन वीजनम् आरब्धवान्। अत्रान्तरे महाराजस्य वक्षस्थले एका मक्षिका उपविष्टा। वानरः व्यजनेन तां दूरीकर्तुं पुनः पुनः प्रयत्नं कृतवान्, तथापि मक्षिका ततः दूरं न गता। तदा सः स्वभावचपलः मूर्खः वानरः कुपितः सन् तीक्ष्णं खड्गं गृहीत्वा तस्याः उपरि प्रहारं कृतवान्। मक्षिका उड्डीय ततः गता। खड्गप्रहारेण महाराजस्य वक्षस्थलं विदीर्णं जातम्, तेन महाराजः मृतः अभवत्। कथा समाप्ता।